युगद्रष्टा आचार्य प्रवर श्री ज्ञानचंद जी महाराज साहब द्वारा णमोत्थणम प्रचार प्रसार के सिल्वर वर्ष के उपलक्ष्य में प्रस्तुत है श्री णमोत्थणम महाजाप विधि 20वां आचार्य पद दिवस 30 अप्रैल 2025। सभी समस्याओं का एक समाधान, सभी रोगों का एक निदान, णमोत्थणम जाप। श्री णमोत्थणम का पाठ शाश्वत है। इसका दूसरा नाम शक्रस्त्व है। 64 इंद्र और असंख्य सम्यक दृष्टि देवी देवता जब भी सिद्ध और अरिहंतों की स्तुति करते हैं वो इसी पाठ से करते हैं, इसलिए यह पाठ सभी देवी देवता के परिचित है। इस पाठ से सर्वप्रथम तो कर्म निर्जरा होती है, दुर्भाग्य मिटता है, सद्भाग्य खिलता है। जिस पुण्योदय से सभी समस्याओं का समाधान एवं सभी रोगों का निदान होता चला जाता है। दैविक शक्ति का भी सहायक होना सहज है। इस पाठ के करने से अरिहंतों की शुद्धतम आत्मा से सुवासित हो मन, वचन, काया की सर्वश्रेष्ठ तरंगे निकलकर संबंधित व्यक्ति के कार्य की सिद्धि में परम सहायक बनती हैं। परम पूज्य युगद्रष्टा युगस्रष्टा आचार्य प्रवर श्री ज्ञानचंद जी महाराज साहब ने अपनी उत्कृष्ट प्रतिभा से णमोत्थणम एवं उनके महात्म्य को विभिन्न रूपों में वैज्ञानिक तरीके से समझाया है और हजारों बार सामूहिक रूप से पाठ भी करवाए हैं। परिणाम स्वरूप पूरे देश में लाखों लोग णमोत्थणम का पाठ कर रहे हैं। इस पाठ से चमत्कारिक ढंग से अचिंत्य लाभ पाने वालों के हजारों प्रसंग सामने आ चुके हैं, आ रहे हैं। लोगों की सोच से परे अनहोने कार्य भी संपन्न हुए हैं। कैंसर जैसे असाध्य रोग भी ठीक हुए हैं। कोई रोग और समस्या ऐसी नहीं है जो इससे ठीक न हो। आवश्यकता है प्रभु भक्ति के साथ ही कर्म निर्जरा करने की। णमोत्थणम पर आचार्य प्रवर की करीब 400 पृष्ठ की पुस्तक भी प्रकाशित है। इसके अतिरिक्त सचित्र पुस्तकें, कैलेंडर आदि कई रूपों में णमोत्थणम का प्रचार प्रसार किया जा रहा है। अब श्री णमोत्थणम ज्ञान तीर्थ बनना भी प्रस्तावित है। सन 2001 से आचार्य प्रवर ने सतत पुरुषार्थ के द्वारा णमोत्थणम को देश भर में एक नई पहचान दी है। शास्त्र सम्मत नई व्याख्याएं दी हैं, पाठ करने की विधि बताई है। आज के युगीन परिप्रेक्ष्य में णमोत्थणम प्रस्तुत करने का एकमात्र श्रेय युगद्रष्टा युगस्रष्टा आचार्य प्रवर श्री ज्ञानचंद्र जी महाराज साहब को जाता है। अब तो करीब सभी संप्रदाय के संत सती, श्रावक श्राविका णमोत्थणम का पाठ कर रहे हैं। यह अच्छी बात है। इस पाठ की विधि जन जन तक सुबोध गम्य तरीके से पहुंचाने के लिए यह उपक्रम किया गया है। आशा है आप इसे सुनकर समझकर णमोत्थणम जाप करके अपना जीवन सफल बनाएंगे। शक्रस्त्व जाप करने की विधि। सर्वप्रथम नवकार महामंत्र। नमो अरिहंताणं, नमो सिद्धाणं, नमो आयर्याणं, नमो वज्रायाणं, नमो लोए सव्वसाहुणं, ऐसो पंचनमुक्कारो सव्वपावपणासनो, मंगलाणं च सव्वेसिं परमं हवै मंगलम्। गुरु वंदना। तिक्खुतो आयाहीणं पयाहीणं करेमि वन्दामि नमंसामि सत्कारेमि सम्मानेमि। कल्याणं मङ्गलं देव्यं चेय्यं पजुवासामि मत् एण वन्दामि। तिक्खुतो आयाहीणं पयाहीणं करेमि वन्दामि णमंसामि सत्कारेमि सम्मानेमि कल्याणं मङ्गलं देव्यं चेय्यं पजुवासामि मत् एण वन्दामि। तिक्खुतो आयाहीणं पयाहीणं करेमि वन्दामि णमंसामि सत्कारेमि सम्मानेमि कल्याणं मङ्गलं देव्यं चेय्यं पजुवासामि मत् एण वन्दामि। इर्यावाह्यम सूत्र। इच्छाकारिणं सन्धिसः भगवन् इर्यावह्यं पडिक्कमामि इच्छं इच्छामि पडिक्कमियुं इर्यावह्याय विराहणाय गमनागमने पाणक्कमणे बीयक्कमणे हरियक्कमणे ओसा उत्तिं पणग दग्ग मट्टी मक्कडा संताणा संकमणे जे मे जीवा विराहिया एगिंदिया बे इंदिया ते इंदिया चौरिंदिया पंचिंदिया अभिहया वत्तिया लेसिया संघाया संगठिया परियाविया किलामिया उद्दविया ठाणाओ ठाणं संकामिया जीवियाओ ववरोविया तस्मिच्छामि दुक्कडम्। खामेमी सवे जीवा का पाठ। खामेमि सव्वे जीवा खमन्तु मे मित्ति मे सव्वभूयेषु वैरं मज्जं न केणै। एवमहम् आलोय्यं निन्दियं गर्ह्यं दुगञ्चियं सम्मं तिविहीनं पडिकन्तो वन्दामि जिणचौविसम्। चार शरण। अरिहन्ते शरणं पवज्जामि सिद्धे शरणं पवज्जामि साहु शरणं पवज्जामि केवली पाणन्तं धम्मं शरणं पवज्जामि। अरिहंत शरण। अरिहन्ते शरणं पवज्जामि अरिहन्ते शरणं पवज्जामि अरिहन्ते शरणं पवज्जामि अरिहन्ते शरणं पवज्जामि अरिहन्ते शरणं पवज्जामि। प्रवज्जा। पवज्जामि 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 पवज्जामि। गुरु शरण। ज्ञानेश शरणं पवज्जामि ज्ञानेश शरणं पवज्जामि ज्ञानेश शरणं पवज्जामि ज्ञानेश शरणं पवज्जामि ज्ञानेश शरणं पवज्जामि। नमोत्थुणम का पाठ सिद्धों के लिए। नमोत्थुणम अरिहंताणं भगवंताणं आईगराणं तित्थयराणं संयंसं बुद्धाणं पुरिसुत्तमाणं पुरिससिंहाणं पुरिसवर पुंडरियाणं पुरिसवर गंधहत्थिणं लोगुत्तमाणं लोगनहाणं लोगहियाणं लोगपैवाणं लोगपजोगराणं अभयदयाणं चक्षुदयाणं मग्गदयाणं शरणदयाणं जीवदयाणं बोहिदयाणं धम्मदयाणं धम्मदेशयाणं धम्मनायगाणं धम्मसारहीणं धम्मवर चाहुरन्त चक्रवट्टिणं दीवोत्ताणं शरणगै पैठा अपडिहय वरणाण दंसणधराणं वियटक्षौमाणं जीर्णाणं जावयाणं तिन्नाणं तारयाणं बुद्धाणं बोहयाणं मुत्ताणं। मो अगाणं सव्वनूणं सव्वदरीसिणं शिव मयल मरुव मणन्त मखय मव्वाबा मपूणरावित्तिं सिद्धिगै नामधेयं ठाणं संपत्ताणं नमोजिनाणं जियभयाणं। नमोत्थुणम का पाठ अरिहंतों के लिए। नमोत्थुणं अरिहन्ताणं भगवन्ताणं आयिगराणं तित्थयराणं सयंसं बुद्धाणं पुरिसुत्तमाणं पुरिससिंहाणं पुरिसवर पुण्डरियाणं पुरिसवर गन्धहत्थिणं लोगुत्तमाणं लोगनहाणं लोगहियाणं लोगपैवाणं लोगपजोगराणं अभयदयाणं चक्षुदयाणं मग्गदयाणं शरणदयाणं जीवदयाणं बोहिदयाणं धम्मदयाणं धम्मदेशयाणं धम्मनायगाणं धम्मसारहीणं धम्मवर चाऊरन्त चक्रवर्तिणं दीवोत्ताणं शरणगै पैठा अपडिहय वरणाण दंसधराणं वियटचौमाणं जीणाणं जावयाणं तिन्नाणं तारयाणं बुद्धाणं बोहयाणं मुत्ताणं मो अगाणं सव्वनूणं सव्वदरीसिणं शिव मयल मरुव मणन्त मखय मव्वाबा मपूणरावित्तिं सिद्धिगै नामधेयं ठाणं सम्पवियुकामाणं नमोजिनाणं जियभयाणं। नमोत्थुणं अरिहन्ताणं भगवन्ताणं आयिगराणं तित्थयराणं सयंसं बुद्धाणं पुरिसुत्तमाणं पुरिससिंहाणं पुरिसवर पुण्डरियाणं पुरिसवर गन्धहत्थिणं लोगुत्तमाणं लोगनहाणं लोगहियाणं लोगपैवाणं लोगपजोगराणं अभयदयाणं चक्षुदयाणं मग्गदयाणं शरणदयाणं जीवदयाणं बोहिदयाणं धम्मदयाणं धम्मदेशयाणं धम्मनायगाणं धम्मसारहीणं धम्मवर चाऊरन्त चक्रवर्तिणं दीवोत्ताणं शरणगै पैठा अपडिहय वरणाण दंसधराणं वियटचौमाणं जीणाणं जावयाणं तिन्नाणं तारयाणं बुद्धाणं बोहयाणं मुत्ताणं मो अगाणं सव्वनूणं सव्वदरीसिणं शिव मयल मरुव मणन्त मखय मव्वाबा मपूणरावित्तिं सिद्धिगै नामधेयं ठाणं सम्पवियुकामाणं नमोजिनाणं जियभयाणं। नमोत्थुणं अरिहन्ताणं भगवन्ताणं आयिगराणं तित्थयराणं सयंसं बुद्धाणं पुरिसुत्तमाणं पुरिससिंहाणं पुरिसवर पुण्डरियाणं पुरिसवर गन्धहत्थिणं लोगुत्तमाणं लोगनहाणं लोगहियाणं लोगपैवाणं लोगपजोगराणं अभयदयाणं चक्षुदयाणं मग्गदयाणं शरणदयाणं जीवदयाणं बोहिदयाणं धम्मदयाणं धम्मदेशयाणं धम्मनायगाणं धम्मसारहीणं धम्मवर चाऊरन्त चक्रवर्तिणं दीवोत्ताणं शरणगै पैठा अपडिहय वरणाण दंसधराणं वियटचौमाणं जीणाणं जावयाणं तिन्नाणं तारयाणं बुद्धाणं बोहयाणं मुत्ताणं मो अगाणं सव्वनूणं सव्वदरीसिणं शिव मयल मरुव मणन्त मखय मव्वाबा मपूणरावित्तिं सिद्धिगै नामधेयं ठाणं सम्पवियुकामाणं। नमो जिणाणं जियभयाणं। नमोत्थुणम् अरिहन्ताणं भगवन्ताणम् आयिगराणं तित्थयराणं सयं सं बुद्धाणं पुरिसुत्तमाणं पुरिससिंहाणं पुरिसवर पुण्डरीयाणं पुरिसवर गन्धहत्थिणं लोगुत्तमाणं लोगनहाणं लोगहियाणं लोगपैवाणं लोगपजोगराणं अभयदयाणं चक्षुदयाणं मक्कदयाणं शरणदयाणं जीवदयाणं बोहिदयाणं धम्मदयाणं धम्मदेशयाणं धम्मनायगाणं धम्मसारहीणं धम्मवर चाऊरन्त चक्रवर्तिणं दीवोत्ताणं शरणगै पैठा अपडिहय वरणाण दंसधराणं वियटचौमाणं जीणाणं जावयाणं तिन्नाणं तारयाणं बुद्धाणं बोहयाणं मुत्ताणं मोअगाणं सव्वनूनं सव्वदरीसिणं शेव मयल मरुव मणन्त मखय मव्वाबा मपूर्णरावित्तिं सिद्धिगै नामधेयं ठाणं सम्पवियुकामाणं नमो जिणाणं जियभयाणं। नमोत्थुणम् अरिहन्ताणं भगवन्ताणम् आयिगराणं तित्थयराणं सयं सं बुद्धाणं पुरिसुत्तमाणं पुरिससिंहाणं पुरिसवर पुण्डरीयाणं पुरिसवर गन्धहत्थिणं लोगुत्तमाणं लोगनहाणं लोगहियाणं लोगपैवाणं लोगपजोगराणं अभयदयाणं चक्षुदयाणं मक्कदयाणं शरणदयाणं जीवदयाणं बोहिदयाणं धम्मदयाणं धम्मदेशयाणं धम्मनायगाणं धम्मसारहीणं धम्मवर चाऊरन्त चक्रवर्तिणं दीवोत्ताणं शरणगै पैठा अपडिहय वरणाण दंसधराणं वियटचौमाणं जीणाणं जावयाणं तिन्नाणं तारयाणं बुद्धाणं बोहयाणं मुत्ताणं मोअगाणं सव्वनूनं सव्वदरीसिणं शेव मयल मरुव मणन्त मखय मव्वाबा मपूर्णरावित्तिं सिद्धिगै नामधेयं ठाणं सम्पवियुकामाणं नमो जिणाणं जियभयाणं। नमोत्थुणम् अरिहन्ताणं भगवन्ताणम् आयिगराणं तित्थयराणं सयं सं बुद्धाणं पुरिसुत्तमाणं पुरिससिंहाणं पुरिसवर पुण्डरीयाणं पुरिसवर गन्धहत्थिणं लोगुत्तमाणं लोगनहाणं लोगहियाणं लोगपैवाणं लोगपजोगराणं अभयदयाणं चक्षुदयाणं मक्कदयाणं शरणदयाणं जीवदयाणं बोहिदयाणं धम्मदयाणं धम्मदेशयाणं धम्मनायगाणं धम्मसारहीणं धम्मवर चाऊरन्त चक्रवर्तिणं दीवोत्ताणं शरणगै पैठा अपडिहय वरणाण दंसधराणं वियटचौमाणं जीणाणं जावयाणं तिन्नाणं तारयाणं बुद्धाणं बोहयाणं मुत्ताणं मोअगाणं सव्वनूनं सव्वदरीसिणं शेव मयल मरुव मणन्त मखय मव्वाबा मपूर्णरावित्तिं सिद्धिगै नामधेयं ठाणं सम्पवियुकामाणं नमो जिणाणं जियभयाणं। नमोत्थुणम् अरिहन्ताणं भगवन्ताणम् आयिगराणं तित्थयराणं सयं सं बुद्धाणं पुरिसुत्तमाणं पुरिससिंहाणं पुरिसवर पुण्डरीयाणं पुरिसवर। गन्धहत्थिणं लोगुत्तमाणं लोगनहाणं लोगहियाणं लोगपैवाणं लोगपजोगराणं अभयदयाणं चक्षुदयाणं मग्गदयाणं शरणदयाणं जीवदयाणं बोहिदयाणं धम्मदयाणं धम्मदेशयाणं धम्मनायगाणं धम्मसारहीणं धम्मवर चाउरन्त चक्रवर्तिणं दिवोत्ताणं शरणगै पैठा अपडिहय वरणाण दंसधराणं वियटचौमाणं जीर्णाणं जावयाणं तिन्नाणं तारयाणं बुद्धाणं बोहयाणं मुत्ताणं मोअगाणं सव्वनूनं सव्वदरीसिणं शेव मयल मरुव मणन्त मखय मव्वाबा मपूर्णरावित्तिं सिद्धिगै नामधेयं ठाणं सम्पवियुकामाणं णमोजिनाणं जियभयाणं। नमोत्थुणं अरिहन्ताणं भगवन्ताणं आयिगराणं तित्थयराणं संयं सं बुद्धाणं पुरिसुत्तमाणं पुरिससिंहाणं पुरिसवर पुण्डरीयाणं पुरिसवर गन्धहत्थिणं लोगुत्तमाणं लोगनहाणं लोगहियाणं लोगपैवाणं लोगपजोगराणं अभयदयाणं चक्षुदयाणं मग्गदयाणं शरणदयाणं जीवदयाणं बोहिदयाणं धम्मदयाणं धम्मदेशयाणं धम्मनायगाणं धम्मसारहीणं धम्मवर चाउरन्त चक्रवर्तिणं दिवोत्ताणं शरणगै पैठा अपडिहय वरणाण दंसधराणं वियटचौमाणं जीर्णाणं जावयाणं तिन्नाणं तारयाणं बुद्धाणं बोहयाणं मुत्ताणं मोअगाणं सव्वनूनं सव्वदरीसिणं शेव मयल मरुव मणन्त मखय मव्वाबा मपूर्णरावित्तिं सिद्धिगै नामधेयं ठाणं सम्पवियुकामाणं णमोजिनाणं जियभयाणं। नमोत्थुणं अरिहन्ताणं भगवन्ताणं आयिगराणं तित्थयराणं संयं सं बुद्धाणं पुरिसुत्तमाणं पुरिससिंहाणं पुरिसवर पुण्डरीयाणं पुरिसवर गन्धहत्थिणं लोगुत्तमाणं लोगनहाणं लोगहियाणं लोगपैवाणं लोगपजोगराणं अभयदयाणं चक्षुदयाणं मग्गदयाणं शरणदयाणं जीवदयाणं बोहिदयाणं धम्मदयाणं धम्मदेशयाणं धम्मनायगाणं धम्मसारहीणं धम्मवर चाउरन्त चक्रवर्तिणं दिवोत्ताणं शरणगै पैठा अपडिहय वरणाण दंसधराणं वियटचौमाणं जीर्णाणं जावयाणं तिन्नाणं तारयाणं बुद्धाणं बोहयाणं मुत्ताणं मोअगाणं सव्वनूनं सव्वदरीसिणं शेव मयल मरुव मणन्त मखय मव्वाबा मपूर्णरावित्तिं सिद्धिगै नामधेयं ठाणं सम्पवियुकामाणं णमोजिनाणं जियभयाणं। नमोत्थुणं अरिहन्ताणं भगवन्ताणं आयिगराणं तित्थयराणं संयं सं बुद्धाणं पुरिसुत्तमाणं पुरिससिंहाणं पुरिसवर पुण्डरीयाणं पुरिसवर गन्धहत्थिणं लोगुत्तमाणं लोगनहाणं लोगहियाणं लोगपैवाणं लोगपजोगराणं अभयदयाणं चक्षुदयाणं मग्गदयाणं शरणदयाणं जीवदयाणं बोहिदयाणं धम्मदयाणं धम्मदेशयाणं धम्मनायगाणं। धम्मसारहीणं धम्मावर चाउरन्त चक्रवट्टिणं दीवोत्ताणं शरणगै पयिट्ठा अपडिहय वरणाण दंसधराणं वियटचोमाणं जीर्णाणं जावयाणं तिन्नाणं तारयाणं बुद्धाणं बोहयाणं मुत्ताणं मोअगाणं सव्वनोणं सव्वदरीसिणं शेव मयल मरुव मणन्त मखय मव्वाबा मपूर्णरावित्तिं सिद्धिगै नामधेयं ठाणं सम्पवियुकामाणं नमोजिणाणं जियभयाणं। नमोत्थुणं अरिहन्ताणं भगवन्ताणं आयिगराणं तित्थयराणं संयं सं बुद्धाणं पुरिसुत्तमाणं पुरिससिंहाणं पुरिसवर पुण्डरियाणं पुरिसवर गन्धहत्थिणं लोगुत्तमाणं लोगनहाणं लोगहियाणं लोगपैवाणं लोगपजोगराणं अभयदयाणं चक्षुदयाणं मग्गदयाणं शरणदयाणं जीवदयाणं बोहिदयाणं धम्मदयाणं धम्मदेशयाणं धम्मनायगाणं धम्मसारहीणं धम्मावर चाउरन्त चक्रवट्टिणं दीवोत्ताणं शरणगै पयिट्ठा अपडिहय वरणाण दंसधराणं वियटचोमाणं जीर्णाणं जावयाणं तिन्नाणं तारयाणं बुद्धाणं बोहयाणं मुत्ताणं मोअगाणं सव्वनोणं सव्वदरीसिणं शेव मयल मरुव मणन्त मखय मव्वाबा मपूर्णरावित्तिं सिद्धिगै नामधेयं ठाणं सम्पवियुकामाणं नमोजिणाणं जियभयाणं। नमोत्थुणं अरिहन्ताणं भगवन्ताणं आयिगराणं तित्थयराणं संयं सं बुद्धाणं पुरिसुत्तमाणं पुरिससिंहाणं पुरिसवर पुण्डरियाणं पुरिसवर गन्धहत्थिणं लोगुत्तमाणं लोगनहाणं लोगहियाणं लोगपैवाणं लोगपजोगराणं अभयदयाणं चक्षुदयाणं मग्गदयाणं शरणदयाणं जीवदयाणं बोहिदयाणं धम्मदयाणं धम्मदेशयाणं धम्मनायगाणं धम्मसारहीणं धम्मावर चाउरन्त चक्रवट्टिणं दीवोत्ताणं शरणगै पयिट्ठा अपडिहय वरणाण दंसधराणं वियटचोमाणं जीर्णाणं जावयाणं तिन्नाणं तारयाणं बुद्धाणं बोहयाणं मुत्ताणं मोअगाणं सव्वनोणं सव्वदरीसिणं शेव मयल मरुव मणन्त मखय मव्वाबा मपूर्णरावित्तिं सिद्धिगै नामधेयं ठाणं सम्पवियुकामाणं नमोजिणाणं जियभयाणं। चत्तारि मंगलम का पाठ। चत्तारि मंगलम अरिहंता मंगलम सिद्धा मंगलम साहू मंगलम केवली पन्नत्तो धम्मो मंगलम। चत्तारि लोगुत्तमा अरिहंता लोगुत्तमा सिद्धा लोगुत्तमा साहू लोगुत्तमा केवली पन्नत्तो धम्मो लोगुत्तमो। चत्तारि शरणं पवच्छामि अरिहन्ते शरणं पवच्छामि सिद्धे शरणं पवच्छामि साहु शरणं पवच्छामि केवली पन्नत्तं धम्मं शरणं पवच्छामि। अरिहंतों का शरणा, सिद्धों का शरणा, साधुओं का शरणा, केवली प्ररूपित दया धर्म का शरणा। चार शरणा दुर्गति हरणा और न शरणा कोय, जो भवि प्राणी आदरे अक्षय अमर पद होय।